पाठ ए सुभाषितानि एक प्रथमे नार्जित विद्या द्वितीये नार्जितम धनम तृतीये नार्जितम पुण्यम चतुर्थे किम करिष्यति दो यथा चित्तम तथा वाचा तथा क्रिया चित्ते वाची क्रियायाम च साधु नाम एक रूपता तीन न कश्चित कस्यचित मित्रम न कस्यचित कश्चित रिपुः व्यवहारेण एव जायन्ते मित्राणि रिपवस्थता चार दुर्जनेन समं सख्यम दवेशम चापि न कार्येत उष्णः दहति च अंगारः शीतः कृष्णायते करम् पांच षट् दोषः पुरुषेणः हातव्या भूतिमिच्छता निद्रा तंद्रा भयं क्रोधः आलस्यं दीर्घसूत्रता